सुदर्शन षड्गम् सहस्रादित्य संगासं सहस्रवदनं परं सहस्रदोष सहस्रारं प्रवत्येकं सुदर्शनं हसन्तं हारकेयूर मकुडाङ्गद भूषणै लोभनैर्भूषितधनुं प्रवत्येकं सुदर्शनं स्राकारसहितं मन्त्रं वदनं शत्रुनिग्रहं सर्वरोगप्रशमनं प्रवत्येकं सुदर्शनं रणत्किङ्किणिजालेन राक्षसघ्नं महात्पुतं व्युक्तकेशं विरूपाक्षं प्रवत्येकं सुदर्शनं हुङ्कारभैरवं भीमं प्रणतार्तिहरं प्रभुं सर्वपापप्रशमनं प्रवत्येकं सुदर्शनं पट्कारस्तमनिर्देश्य दिव्यमन्त्रेण संयुतं शिवं प्रसन्नवदनं प्रवद्येकं सुदर्शनम् एतैष्टभ्ये स्तुतो देव प्रसन्न श्रीसुदर्शनः रक्षां करोति सर्वात्मा सर्वत्र विजयी भवेत्।